सभायै नमः। नैषधं श्रीहर्षस्य पंचमहाकाव्यानि प्रसिद्धानि। महाकाव्यं नाम महत् च तत् काव्यं च महाकाव्यं। महत् आकारेण विषयेन च। आकारमपि महत् भवति, बृहत् भवति, विषयश्च बृहत् भवति। न केवलं कथा, कथाच्छलेन राजानां नीतिस्तदिह कथ्यते इति पंचतंत्रे वर्तते। उपरि कथाः वर्तन्ते। कथाच्छलेन कथामिषया नीतिः अत्र उपदिश्यते। एवमेव महाकाव्येषु कथा भवति, नायकः भवति, नायिका भवति, प्रतिनायकः भवति, युद्धं भवति, विजयः भवति, सर्वं भवति। किन्तु सारगर्भतया नीतिः पठितॄणां कृते यत् संस्कारं प्रददाति तत् प्रधानं भवति। कथा प्रधानं न, नीतिः, एथिक्स, मोरालिटी, वैल्यूज ऑफ द लाइफ, जीवनस्य उपयोगकराः संस्काराः तत्र उपदिश्यन्ते। मनोरंजन मात्र ही काव्य का उद्देश्य नहीं। काव्यस्य उद्देश्यः प्रयोजनं केवलं मनोरंजनं न, मनोरंजनेन साकम् उपदेशः। यत् श्रुत्वा आचरणं कृत्वा उत्तमः मानवः भवति। तद् उपदेशः प्रधानतया भवन्ति महाकाव्येषु। महाकाव्यं विज्ञानकोशः, एन्सैक्लोपीडिया। तत्र सर्वे भवन्ति, सर्वाणि शास्त्राणि भवन्ति, व्यवहारज्ञानं वर्तते, सर्वं भवति तत्र। बहूनि महाकाव्यानि सन्ति। सहस्रशः महाकाव्यानि सन्ति। शतं न, सहस्राधिकम्। इदानीमपि लिखन्ति। सीतायनमिति महाकाव्यं लिखितं काश्यां। प्रतापराणीयमिति ओगेटि परीक्षित शर्मणा लिखितं। रामकीर्ति महाकाव्यमिति सत्यव्रतशास्त्रिणः ज्ञानपीठ अवार्ड अपि दत्तं। संस्कृत महाकाव्यस्य ज्ञानपीठमपि आगतम्। अस्मिन् वर्षे ज्ञानपीठं कस्मै आगतं? रामभद्राचार्य गुल्जर। रामभद्राचार्य प्रज्ञाचक्षुः, सूरदास इव। किन्तु बहूनि काव्यानि लिखितवान्। प्रत्यहमपि पुराणप्रवचनं, रामायण उपन्यासाः, महाभारत उपन्यासाः सर्वत्र प्रचलन्ति। आस्था तत्रापि आगमिष्यन्ति ते विश्वप्रसिद्धाः। अयोध्या विषये ते एव साक्ष्यं दत्तवन्तः।
ज्ञानी महाज्ञानी हैदराबाद नगरमपि आगतवान् अत्रैव मया दर्शनं प्राप्तं गोशामहल् स्टेडियं वर्तते पोलीस् ग्रौण्ड्स् तत्र मार्वाडी जनैः तस्य सप्ताह कार्यक्रमः रामायण सप्ताहः आयोजितः ते आगताः अत्र सर्वत्र भ्रमणं कुर्वन्ति ते एकस्मिन् स्थाने न वसन्ति विदेशेष्वपि गच्छन्ति सः ज्ञानपीठं प्राप्तवान् तथैव संस्कृत महाकाव्यस्यापि सत्यव्रतशास्त्री इति 2 वर्षात् पूर्वं तस्य रामकीर्ति महाकाव्यस्य ज्ञानपीठ अवार्ड दत्तं रामकीर्ति महाकाव्यं थाईलैंड मध्ये या रामायण कथा वर्तते श्रीरामः न केवलं भारते परिमितः नास्ति अन्येष्वपि देशेषु तस्य कथा प्रसिद्धा वर्तते थाईलैंड देशे रामकीर्तिरिति कथा वर्तते श्रीरामस्य कथैव तदाधारीकृत्य रामकीर्ति महाकाव्यं लिखितं तस्मै ज्ञानपीठ अवार्ड दत्तं संस्कृत भाषायां सहस्राणि महाकाव्यानि सन्ति रामायणात् आरभ्य महाकाव्यगंगा अद्यापि प्रवहत्येव अद्यापि लिखन्तः सन्ति संस्कृतमहाकाव्यानि संस्कृतमहाकवयः सन्ति महाकाव्यं नाम मया उक्तं तत्र 18 वर्णनैः भवितव्यम् 18 वर्णनं तत्र श्लोकः वर्तते नगर अर्णव संधिः नगरार्णव शैलर्तु नगरार्णव शैलर्तु नगर अर्णव शैल ऋतु नगरः राजधानी अर्णवः समुद्रः शैलः पर्वतः ऋतुः ज्ञायते एव 6 ऋतवः सन्ति मासद्वयात्मकः एकः ऋतुः नगरार्णवशैलर्तु नगरार्णवशैलर्तु शैल प्लस ऋतु संधि शैलर्तु चंद्रार्कोदय वर्णनम चंद्र अर्क उदय वर्णनम चंद्रार्कोदय वर्णनम चंद्रोदयः अर्कोदयः अर्कः नाम सूर्यः सूर्यः सूर्योदय वर्णनम चंद्रोदय वर्णनम अथवा सूर्यास्तमय वर्णनम चंद्रास्तमय वर्णनम चंद्रार्कोदय वर्णनम प्रथमपादः समाप्तः नगरार्णवशैलर्तु चंद्रार्कोदय वर्णनम तदनन्तरम् उद्यान उद्यान सलिलक्रीडा उद्यान सलिलक्रीडा मधुपान मधुपान रथोत्सवः रथ इति महाप्राणः नास्ति रथ रथं रतिः शृङ्गारः रथ उत्सवः रथोत्सवः उद्यान सलिलक्रीडा मधुपान रथोत्सवाः
उद्यानः गार्डन पुष्पोद्यानं सलिलक्रीडा जलक्रीडा मधुपानं तीर्थसेवनं रात्रौ मधुपानं तदनन्तरं रति शृङ्गारोत्सवः रथोत्सवः मधुपान रथोत्सवाः तदनन्तरं द्वितीयश्लोकः मंत्र जूतं मंत्र जूत प्रयाण दिग्विजय यात्रा प्रयाणं प्रयाण आजी युद्धः मंत्र द्यूत प्रयाणाजी मंत्र द्यूत प्रयाण आजी नायकाभ्युदया अपि नायक अभ्युदयः विक्टरी ऑफ द हीरो नायकस्य विजयः नायकाभ्युदया अपि मंत्रः नाम गायत्री मंत्रः इति न मंत्रः नाम डिस्कशन विथ द काउंसिल ऑफ मिनिस्टर्स कैबिनेट डिस्कशन मंत्रः मंत्रिभिः समालोचनं मंत्रः द्यूतः अक्षक्रीडा अक्षैः क्रीडा द्यूतः मंत्र द्यूत तदनन्तरं प्रयाणः दिग्विजय यात्रा प्रयाणम् अन्य राजोपरि युद्धाय गमनं दिग्विजय यात्रा तदनन्तरम् आजी नाम युद्धः नायक प्रतिनायकयोः युद्धः नायक खलनायकयोः युद्धः मंत्र ज्यूत प्रयाण आजी तदनन्तरं नायकाभ्युदयः नायकस्य विजयः प्रतिनायकस्य पराजयः नायकस्य विजयः तद्वर्णनं कर्तव्यम् तदनन्तरं विप्रलम्भः विवाहश्च विप्रलम्भो विवाहश्च विप्रलम्भः नायिकयोः वियोगः तद्वर्णनं कर्तव्यम् कथं सा तं स्मरति कथं सः तां स्मरन् वर्तते इति वियोगः तदनन्तरं तयोः विवाहः विप्रलम्भः विवाहश्च तदनन्तरं पुत्रप्राप्तिः एकः पुत्रः सञ्जातः दशरथस्य 4 पुत्राः सञ्जाताः वसुदेवस्य कति पुत्राः 8 पुत्राः 8 पुत्राः तथा पुत्रोदयवर्णनम् एतानि यत्र वर्ण्यन्ते तत् एतानि यत्र वर्ण्यन्ते तत् महाकाव्यम् उच्यते एतानि यत्र वर्ण्यन्ते तन्महाकाव्यमुच्यते इति 18 वर्णनानि नगर अर्णव शैल ऋतु चंद्रोदय अर्कोदय मंत्र जूत प्रयाण
आजि दश नायकाभ्युदयः विप्रलम्भः विवाहः पुत्रोदयः एतानि यत्र वर्ण्यन्ते तत् महाकाव्यमुच्यते। तेलुगु भाषायां प्रबन्धमिति कथ्यते, तदेव महाकाव्यं। तेलुगु भाषायां प्रबन्धम्। एकं पदम् एकस्यां भाषायाम् अन्यस्मिन् अर्थे, तदेव पदम् अन्यस्यां भाषायाम् अन्यदर्थे भवन्ति। प्रबन्धम् इति तेलुगु भाषायां, हिंदी भाषायां प्रबन्धः नाम मेनेज्मेंट, प्रबंधन स्टडीज मैनेजमेंट, प्रबंधक मैनेजर। मुंडा इति पदं दाक्षिणात्य भाषायां निंदार्थकं, किंतु पंजाबी भाषायां मुंडा नाम पुत्रः, बालकः, बालकः इति शुभार्थे वर्तते। लांछनः इति पदं तेलुगु भाषायां समीचीनार्थे लांछनालु अय्याया, विवाह लांछनालु अन्ये, కానీ తెలుగు हिंदी भाषायां लांछन लगाया, उसके ऊपर ये लांछन लग गया। पदम एकमेव, एकस्यां भाषायाम् एकः अर्थः, तत्पदस्यैव अन्यस्यां भाषायाम् अन्यदर्थः भवति। पदम् एकमेव भवति। ब्रदर् इति गृहे एवं भाषारूपेण, स्थानेनापि भ्राता इति यदा गृहे गच्छते अग्रजः अनुजः, यदि अटव्यां गच्छते अन्ना इति अर्थः अन्यः वर्तते, नक्सलैट् भवति, भ्राता न भवति। यदि चर्च मध्ये ब्रदर इति गच्छते तत्र अन्यत् भवति। बिशप् ब्रदर अनिल, ब्रदर अनिल तस्य नाम अनिल कुमार शास्त्री इति, राजमंड्री गोदावरी तीरस्थः, नलगुंट अत्रे विद्यानगरे शंकरमठ समीपे वेदकुटुंबे इदानीं ब्रदर अनिल संजातः। अनिल कुमार शास्त्री कालमहिमा वर्तते। तदेव फादर इति गृहे उच्यते चेत् पिता भवति, यदि चर्च मध्ये उच्यते चेत् फादर पिता न भवति। बिशप्। तदैव सिस्टर इति गृहे उच्यते चेत् सोदरी भवति। हॉस्पिटल मध्ये सिस्टर इति गच्छते चेत् सोदरी न, नर्स भवति। एवं एकस्यैव पदस्य एकस्यां भाषायाम् अर्थः अन्यः, अन्यस्यां भाषायाम् अर्थः, एकस्मिन् स्थाने अन्यः अर्थः, अन्यस्मिन् स्थाने एवं भवति। तत्र भवति व्यवहारः तादृशः वर्तते। अत एव महाकाव्यं तेलुगु भाषायां प्रबन्धम्। अस्माकं यदा संस्कृतभाषायां पञ्चमहाकाव्यानि सन्ति, तदैव तेलुगु भाषायामपि पञ्चप्रबन्धानि सन्ति। मनुचरित्रम्, अल्लसानि पेद्दन मनुचरितं लिखितवान्। प्रवरवरोधिन्योः चरितं। प्रवरः राजमंड्री श्रोत्रिय ब्राह्मणः, नित्याग्निहोत्री, संध्यावंदननिष्ठः, पवित्र गृहस्थाश्रमी। सः
एकः तस्य गृहम् अतिथिः आगतः। अतिथेः आतिथ्यं कृत्वा पृष्टवान्, भवान् कुत्रतः आगतः? सः उक्तवान्, मया कुत्रतः, मया सर्वत् अटितं, बद्रीनाथ दृष्टं, केदारनाथ दृष्टं, ऋषिकेश दृष्टं, हरिद्वार दृष्टं, काशी दृष्टं, उज्जैन दृष्टं, नासिका दृष्टं, भद्राचल दृष्टं, रामेश्वरं दृष्टं, त्रिवेण्डं दृष्टं, गंगायां स्नानं कृतः, नर्मदायां, कपिलायां, कृष्णवेण्यां, सरस्वत्यां, यमुनायां, रावीनद्यां। तदा उक्तवान्, कथं भवता दृष्टम् एतानि सर्वाणि दर्शनीयानि इति चेत् बहुकालम् अपेक्षते किल? तदा सः उक्तवान्, मम समीपे एकम् औषधं वर्तते, लेपनं। तत् पादयोः लेपनं क्रियते चेत् बद्रीनाथं गन्तुम् इच्छामि, अन्यस्मिन् क्षणे बद्रीनाथे भविष्यति। गमनम् एतत् किमपि नास्ति, मनस् तत् लेपनं, पादयोः स्पर्शः, पादयोः लेपनं कर्तव्यम्। अहं तिरुपतिनगरं गन्तुम् इच्छामि, द्वितीयक्षणे तिरुपत्याम् एवम् औषधं लेपनं वर्तते इति। तदा प्रवरः उक्तवान्, मह्यमपि दीयताम्, मयापि तीर्थाटनं कर्तव्यमिति इच्छा वर्तते। तीर्थक्षेत्राणि दर्शनीयानि मम इच्छा, किन्तु मम नित्यकर्म प्रातः सन्ध्यावन्दनं, माध्याह्निकसन्ध्यावन्दनं, सायं सन्ध्यावन्दनं, प्रातः अग्निहोत्र हवनं, सायम् अग्निहोत्र हवनम्, अतिथिपूजा, पञ्चयज्ञाः, एतेषु नित्यकर्मसु बद्धाः अहं कुत्रापि गन्तुम् अशक्तः। किन्तु भवता उक्तं लेपनं वर्तते, तद् मह्यमपि दीयताम्। अहमपि काशीं द्रष्टुमिच्छामि, बद्रीं द्रष्टुमिच्छामि, केदारनाथं द्रष्टुमिच्छामि, नेपाल् देशस्थं पशुपतिनाथमपि द्रष्टुमिच्छामि। इच्छा वर्तते, किन्तु नित्यकर्माणि सन्ति। यदि ये पतन्ति इति कारणेन मया न गतं, किन्तु दर्शनं कर्तव्यमिति इच्छा वर्तते। तत् लेपनं दत्तं तेन, स्वीक्रियताम्। तत् लेपनं कृत्वा अयं हिमालयपर्वतं गतवान्। तत्र पार्वती परमेश्वरौ तत्र वसतः इति आदिदम्पती, तयोः दर्शनं कर्तव्यमिति हिमालयं गतवान्। हिमालयः नाम हिमः, ऐस्। हिमेन अस्य पादयोः लेपनं गतं, किमपि नास्ति तत्र लेपनं। तद्दर्शनं कृत्वा अहं मम गृहं गन्तुम् इच्छामि, पादयोः लेपनमेव नास्ति, कथं गन्तुं शक्यते? अक्षयनिमीलितं मम गृहं गन्तव्यं। पुनः दृष्टवान्, यत्र यत्र सङ्कल्पे हिमालयः तत्रैव वर्तते, गृहं न, ग्रामं न। अरे किं सञ्जातम्? अरे पादयोः लेपनं, किं कर्तव्यम् इदानीं? हिमालयपर्वतः दक्षिणप्रान्तम् आगन्तव्यं। कथम् आगन्तव्यं? सर्वत्र भ्रमणं कुर्वन् आसीत्। एतावत् समये वरूधिनी आगता, तां दृष्टवान्। दृष्ट्वा उक्तवान्, हे वरूधिनी, यव्वतवीवु, समीचीनतया लिखति, यव्वतवीवु अहं मार्गातुच्युतः, लेपः गतः, इंतलु कन्नुलुंड। उच्यतां, कथं मम ग्रामः गन्तुं शक्यते? मम मार्गम् उच्यतां, तत् मार्गेण अहं गन्तुम् इच्छामि। सा उक्तवती, यदा आगतं तदेव गमनमिति सर्वैः ज्ञायते एव।
मया साकं भाषणं कर्तव्यमिति मिशया मां पृच्छसि। त्वं न ज्ञातोऽसि वा? यदा ग्रामात् आगतः अत्र तत् मार्गं जानासि त्वं किमर्थं मां पृच्छसि? केवलं नवीना वनिता वर्तते, बालिका वर्तते, तया साकं भाषणं कर्तव्यमिति एवं त्वया उच्यते इति सा उक्तवती। सः उक्तवान् तदा न, अहं नित्याग्निहोत्री, अबद्धं कदापि मातृवत् परदारेषु इति मम नियमः, तदा न चिन्तनीयमिति सर्वं कथयति। सा कामोद्दीप्ता सती, किमर्थं रे ब्राह्मणः मया सह रमणं क्रियताम् इति उच्यते। तदा सः अग्निहोत्रं सम्प्रार्थ्य, हे अग्निहोत्र, यदि अहं पवित्रः, यदि अहं नित्यं तव उपासनां करोमि, त्वमेव मम शरणं, मम ग्रामं मां नीयतामिति अग्निहोत्रं प्रार्थयति। तस्मिन्नेव क्षणे सः ग्रामम् आगतः। तदा अन्यः एकः राक्षसः वरोधिनीं कामयमानः वर्तते। सः एतत् सर्वं दृष्टवान्। दृष्ट्वा इदानीमेव यदि अहं प्रवररूपेण प्रवरवेषं धृत्वा गच्छामि चेत् सा अङ्गीकरोति इति मायाप्रवरो भूत्वा पुनः तस्याः सकाशं गतवान्। गत्वा मया चिन्तितं किमर्थं ग्रामं गन्तव्यम्, एतादृशी भवती वर्तते, त्वयैव साकं स्थातव्यमिति पुनरागतवान् इति सा सन्तुष्टा वर्तते। एतादृशीं कथां नीत्वा मनुचरित्रम् अल्लसानि पेद्दल, वसुचरित्रं रामराजभूषणः, विजयविलासं चमकुर वेङ्कटकवि, पाण्डुरङ्गविजयं तेनाली रामकृष्ण, एतान्यपि संस्कृत महाकाव्येभ्यः किमपि न्यूनं नास्ति, समीचीनतया। किमर्थं तानि प्रबन्धानि इति उच्यन्ते चेत् तत्र 18 वर्णनं वर्तते। अतः तेलुगु भाषायां तानि प्रबन्धानि इति, संस्कृते पञ्चमहाकाव्यानि इति उच्यन्ते। पञ्चमहाकाव्यानि तु कालिदासस्य महाकाव्यद्वयं रघुवंशः, कुमारसम्भवम्। रघुवंशः, कुमारसम्भवम्, तथैव माघस्य शिशुपालवधं, भारवेः किरातार्जुनीयं, पंचमं श्रीहर्षस्य नैषधीयचरितं, संक्षेपतः नैषधं नैषधं विद्वदौषधम् इति प्रसिद्धं। विदुषामपि औषधसदृशं भवति नैषधमहाकाव्यं। नाम औषधं कटु भवति, कदा तिक्तं भवति, मधुरं न भवति, किन्तु तस्य सेवनेन आरोग्यम् आगमिष्यति। तथैव नैषधकाव्यमपि कटु वर्तते, तिक्तं वर्तते, कठिनं वर्तते। अन्तः गम्यते चेत् आनन्ददायकं भवति, किन्तु उपरि अति कठिनमिव दृश्यते। रघुवंशमिव सरलं न भवति। स्वयं कविः कथयति, ग्रन्थिरिह क्वचित्, अस्मिन् काव्ये मया
ग्रन्थयः ग्रन्थिः नाम मुडि पजिल् मुडि विप्पालि पजिल् उपरि केवलं पठनेन ज्ञानं न भवति तत्र साङ्केतिकतया अर्थः भवति सत्यं किल त्रिनेत्रधारी न तादृशः एव अन्यत् वर्तते तस्यापि त्रीणि नेत्राणि भवन्ति इति नारिकेळ तस्य पजिल् भवति पजिल् रूपेण एवं नैषधीयचरितेपि मया एतादृशाः ग्रन्थयः स्थापिताः पजिल्स् तस्य ग्रन्थीनाम् अन्तः गत्वा तस्य स्फोटनं कर्तव्यं तदा अर्थः ज्ञायते इति स्वयं कविरेव कथयति उपरि नलदमयन्त्योः कथा दृश्यते एषा कथा प्रधाना नास्ति मम उद्देश्यकथा अन्या वर्तते गुंटूरु शेषेन्द्रशर्मणा स्वर्णहंस नाम नैषधकाव्यस्य अन्तरार्थपरिशीलनं कृतम् अत्र हंस सन्देशः वर्तते हंसः नलदमयन्त्योः समीपं गत्वा दूतीकार्यं करोति हंसः नाम कः तेनोक्तं स्वर्णहंसः हंसः परमहंसः गुरुः नाम नलः दमयन्ती उपरि ये दृश्यन्ते नायिका नायकौ तथा न सूफी मते नायिका नाम परमात्मा नायकः नाम साधकः यथा साधकः परमात्मानं प्राप्नोति तत्र गुरुः अपेक्षते हंसः द्वयोर्मेलनं करोति साधक जीवात्म परमात्मयोः मेलनं कदा भवति उपरि नलदमयन्तकथा कः तस्यां कथायाम् इच्छुकः वर्तते जीवात्मनः परमात्मना सह कथम् ऐक्यं भवति तत् प्रतिपादनं हंसद्वारा भवति हंसः नाम परमहंसः गुरुः इति बहवः बहुभिः रीत्या एनं महाकाव्यं व्याख्यानं कृतवन्तः नैषधं विद्वदौषधम् कर्कोटकस्य नागस्य प्रसिद्धः श्लोकः कर्कोटकस्य नागस्य नागः सर्पः कर्कोटकसर्पः सर्पस्य नाम कर्कोटकः इति वर्तते प्रसिद्धः सर्पराजः कर्कोटकस्य नागस्य दमयन्त्याः नलस्य च दमयन्त्याः नलस्य च ऋतुपर्णस्य राजर्षेः ऋतुपर्णः राजा वर्तते नैषधकाव्येपि आगमिष्यति ऋतुपर्णः अश्वविद्याप्रवीणः अश्वभाषामपि जानाति अश्वानां कर्णे कथयति शीघ्रं गच्छ चेत् ते भूमिम् अस्पृच्य उपरि एव गच्छन्ति धावन्ति सः एकः एव अतिवेगेन अश्वचोदकः ऋतुपर्णः एकः एव अश्वचोदकेषु प्रसिद्धः
वेगेन रथ अश्वान् प्रचोदयति, अश्वभाषां जानाति। ऋतुपर्णस्य राजर्षेः, सः राजा ऋषिः, ऋषिसदृशः राजा। कर्कोटकस्य नागस्य, दमयञ्चाः नलस्य च, ऋतुपर्णस्य राजर्षेः श्रवणं कलिनाशनं, तेषां कथानां श्रवणं कलिदोषापहं भवति इति प्रसिद्धं वर्तते। नलदमयन्ती कथा महाभारते विपुलतया वर्णितं वर्तते। नलदमयन्त्योः चरितं, तदेव कथां स्वीकृत्य अस्माकं श्रीहर्षः नैषधीयचरितमहाकाव्यं 22 सर्गैः 22 सर्गैः महाकाव्यं निर्मितवान्। 22 सर्गाः। पंचमहाकाव्येषु एतदेव बृहत् आकारं वर्तते। 22 सर्गैः। भाषापि कठिना वर्तते। बहु दीर्घसमासयुक्ता। गमिकर्मीकृतनैकनीवृतः इति हंसः कथयति नलं प्रति, हे नल, गमिकर्मीकृतनैकनीवृतः। श्रीहर्षोऽपि तेलुगु भाषायां शृङ्गारनैषधम् अनुवादः कृतः एतस्यैव नैषधस्य। सोऽपि गमिकर्मीकृतनैकनीवृतुण्डनै इत्येव लिखत्। तस्य अनुवादं कर्तुं न शक्यते। यत् संस्कृतभाषायां पदं वर्तते गमिकर्मीकृतनैकनीवृतुण्डनै, वृतुण्डनै, तत् प्रत्ययं स्थाप्य तेलुगु कृतवान्। गमिकर्मीकृतनैकनीवृतः नाम अर्थः कः? गमुधातोः कर्मार्थे व्यापृतः भूत्वा, नाम अहं गच्छामि इति। गमिकर्मीकृतः नैकनीवृतः नाम गच्छामि, गच्छामि कृते द्रविडप्राणायामं नासिका एवं वर्तते इति। प्राणायामसमये ओं भूः ओं भुवः इति नासिकां साक्षात् स्पर्शः कर्तुं शक्यते किल, तथा न। द्रविडप्राणायामः नाम गच्छामि, हे नल गच्छामि, गच्छामि इति वक्तव्यं। तदर्थं गमिकर्मीकृतनैकनीवृतः। श्रीहर्षोऽपि गमिकर्मीकृतनैकनीवृतुण्डनै, तदेव अनुवादः, तदेव कृतं। शृङ्गारनैषधमिति अद्भुतं महाकाव्यं तेन अनुवादितं तेलुगु भाषायां। नाट् ट्रान्स्लेशन्, इट् इस् ट्रान्स्क्रियेशन्। अनुवादः न, क्रियेशन्, ट्रान्स्क्रियेशन्। केवलम् अनुवादः न, अनुवादः सामान्यैः क्रियते। एतत् संस्कृतभारतं वेदव्यासस्य मुनित्रयेण कवित्रयेण न केवलम् अनुवादः, इट् इस् ए ट्रान्स्क्रियेशन्। ट्रान्स्लेशन् न भवति, तत् ट्रान्स्क्रियेशन् भवति। सृष्टिः वर्तते। यथा व्यासः अलिखत् तदा नन्नयः, तिक्कनः, अलसानि पेद्दन अपि तत्समानतया, वेदव्याससमानतया न केवलम् अनुवादः, अनुसृजनं कृतवन्तः, सृष्टिं कृतवन्तः।
नूतनं भारतमेव ते निर्मितवन्तः। ट्रान्स्क्रियेशन् अल्पं न भवति, अनुवादः इति पदं लघु भवति, लघु। ट्रान्स्क्रियेशन् सृष्टिः, अनुसृष्टिः, अनुसृष्टिः ततोपि अधिकमेव तैः लिखितं। रामायणमपि तुलसीदासेन रामचरितमानसरूपेण न केवलम् अनुवादः, ट्रान्स्क्रियेशन्। भाषा निबद्ध मञ्जुलमातनोति इति कथयति सः। भाषायाम् अहम् इदानीं तस्य अनुसृजनं करोमि, अनुसृजनम्, अनुवादः नास्ति, अनुसृजनं। कुत्र कुत्रापि वाल्मीकेः अधिकतया वर्णनं करोति। तदेव पोतनामच्योपि, पोतन अस्माकं पोतना अपि वेदव्यास श्रीमद्भागवतं तेलुगु भाषायाम् अनुवादः न, ट्रान्स्क्रियेशन्। मूलभागवतादपि भक्तिम् अधिकतया तत्र संयोजयति। प्रह्लादचरिते वा, गजेन्द्रमोक्षे वा, रुक्मिणीकल्याणे वा पोतनः स्वयं भूत्वा व्यासादपि अधिकं लिखति। तन्मयो भूत्वा ट्रान्स्क्रियेशन् एतत्। तथैव महाभारतमपि कवित्रयस्य तत् न केवलम् अनुवादः, वेदव्यासस्य पुस्तकस्य अनुवादः नास्ति, भाषान्तरीकरणं वर्तते, किन्तु अनुसृजनम्, अनुसृष्टि, ट्रान्स्क्रियेशन्। मूलभारतात् किञ्चिदपि न्यूनं न भवति तेलुगुभारतं। रामचरितमानसमपि वाल्मीकिरामायणात् किञ्चिदपि न्यूनं न भवति। पोतनभागवतं श्रीमद्भागवतात् किञ्चिदपि न्यूनं नास्ति। भक्तिविषये अधिकमेव वर्तते। तादृशं कुर्वन्ति। तथैव पञ्चप्रबन्धानपि तेलुगुभाषायां प्रसिद्धानि सन्ति। नलदमयन्त्योः कथा हंसद्वारा द्वयोः मेलनं, हंससन्देशः महाभारते वर्तते। तां कथां स्वीकृत्य 22 सर्गैः ग्रन्थिभिः दीर्घसमासैः कठिनभाषायां सामान्यव्यक्तिः संस्कृतनैषधं ज्ञातुं कष्टं भवति, सुकरं नास्ति। सः एव कथयति। प्रति सर्गान्तश्लोके स्वपरिचयं ददाति। मम पिता हीरकः, मम माता मामल्लदेवी, मम गुरुः न तच्चिन्तामणि मंत्र चिंतित फले। चिन्तामणि मंत्रेण शक्ति मह्यम् आगता। चिन्तामणि मंत्रं तेन विद्वत्ता आगता। अतः एतान् ग्रन्थान् न केवलं नैषधम् अन्यानपि ग्रन्थान् अहं लिखामि। चिन्तामणि मंत्र उपासनां कृत्वा प्राप्तवान्, विद्वत्तां प्राप्तवान्, वैदुष्यं प्राप्तवान्। तस्य संस्कृतं सरल संस्कृतं न, कठिन संस्कृतं। यदा सः श्वशुरगृहम् आगतवान्, श्वशुरगृहनिवासः स्वर्गतुल्यं नराणाम् इति वर्तते। स्वर्गः भुवि श्वशुरगृहः भवति। तादृशी मर्यादा, उपचारः तत्र भवति किल। श्वशुरगृहनिवासे जामाता भवति। एवं श्रीहर्षः अपि तस्य
श्वशुरगृहं गतवान्। कथं वर्तते रे जामाता इति पृष्टवान्। सः संस्कृते उक्तवान्, श्वशुरकृते एकमपि अक्षरं न ज्ञातम्। एषा संस्कृतभाषा वा अन्या भाषा वा इति उक्तवान्। कथमागतम् एतादृशी संस्कृतं तव इति चेत् तच्चिन्तामणिमन्त्रचिन्तितफले चिन्तामणिमन्त्र उपासनं कृतम् इति उक्तवान्। तथा वा? तथा चेत् एवं करणीयं। 6 मासं यावत् 6 months कोर्स् 6 मासं यावत् किं करणीयं? बुद्धिभ्रंश नाम दोण्डकाय बिम्बं मराठी भाषायां बुद्धिभ्रंश इति कथ्यते। बिम्बं बिम्बफलं दोण्डकाय तेन मंచి पंदिरी दोण्डपंदिरी गुल्मं तत्र अधस्तात् अस्य निवासः परमनेंट रेसिडेंस is created by बुद्धिभ्रंशम्। प्रत्याम मेनु अस्य कृते प्रत्यामपि अन्नम् एतन्न ओन्ली वडा मासचक्राण्येव बुद्धिभ्रंशः भवति इति कृत्वा 6 मासं स्थापितं। पुनः श्वशुरः आगत्य हरे जामाता कथं वर्तसे? तदा सः किं कुर्वन् वर्तते इति उक्तवान्। तदा सः उक्तवान् अशेष शेमुषी मोष माश मश्नामि मातुला। अन्यत् 6 मासाः एवमेव भवतु इति सः उक्तवान्। एतादृश प्रतिभा तस्य वर्तते। अशेष शेमुषी मोष माश मश्नामि मातुला। अप्पा पुनः 6 मासं बुद्धिभ्रंश गुल्मे प्रचामपि मासचक्रं प्रातः मध्याह्नं सायङ्काले तदा बुद्धि किञ्चित् न्यूनं भवति इति। तादृशः श्रीहर्षः। नैषधं विद्वदौषधं ताम्बूलद्वयमासनञ्च लभते यः कान्यकुब्जेश्वरात्। कन्नौज किंग आस्थाने अयम् आस्थानपण्डितः आसीत्। सर्वेषां कृते एकमेव ताम्बूलं दीयते। ताम्बूलम् एकमेव दीयते किल, किन्तु अस्य कृते ताम्बूलद्वयम् आसनञ्च परमनेंट सीट इन द कोर्ट। अन्येषां कृते एकस्मिन् दीयते, ते गच्छन्ति, अन्यस्मै दीयते, किन्तु एतस्य परमनेंट सीट। ताम्बूलद्वयमासनञ्च लभते यः कान्यकुब्जेश्वरात्, किंग ऑफ द कन्नौज इति स्वपरिचयं ददाति। महापण्डितः। न केवलं नैषधम्, अन्यानि काव्यान्यपि लिखितानि। कन्नौज परिपालक जयचन्द्रस्य आस्थाने अयम् आस्थानपण्डितः, आस्थानकविः 1168 to 1194 आसीत्। अनेन रचितानि नैषधं प्रथमं वर्तते। ततः स्थैर्यविचारप्रकरणं, स्थैर्यविचारः तत् प्रकरणं लिखितं। स्थैर्यविचारप्रकरणं। कः स्थिरः? स्थिरत्वस्य विचारः तेन लिखितं। तदनन्तरं श्रीविजयप्रशस्तिः, श्रीविजयप्रशस्तिः। अन्यत् खण्डनखण्डखाज्यं, वेद अद्वैत वेदांत ग्रंथम, वेदांत शास्त्र ग्रंथः। खंडन खंड खाज्यम,
खा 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 खण्डन खण्ड खाद्यम् अर्थमेव न ज्ञायते तत् किं वर्तते तदनन्तरं प्रथमं तस्य टैटिल् खण्डन खण्ड खाद्यं तदनन्तरं गौडोर्वीश कुल प्रशस्ति गौड उर्वीश नाम राज्ञा गौडराज्ञां कुल गौडराजकुल प्रशस्तिः अर्णववर्णनं समुद्रवर्णनम् अर्णववर्णनं छन्दः प्रशस्तिः छन्दसः प्रशस्तिः शिवशक्तिसिद्धिः कथं शिवः सिद्ध्यते कथं शक्तिः सिद्ध्यते शिवः शक्तिः द्वयोः सिद्धिः कथं भवति शिवमुद्दिश्य उपासना कर्तव्या अथवा पार्वतीमुद्दिश्य उपासना कर्तव्या वा कथं शिवशक्त्योः सिद्धिः भवति इति उपासना पद्धति ग्रन्थं लिखितवान् तदनन्तरं नवसाहसाङ्कचरितं नवसाहसाङ्कः भोजमहाराजस्य बिरुदु एतत् प्रशस्ति वर्तते नवसाहसाङ्कचरितं तदनन्तरम् ईश्वर अभिसन्धिः ईश्वरेण कुत्र वर्तते ईश्वरः एवं दर्शनीयम् एवं न अत्र वर्तते हृद्देश भगवद्गीता कथयति अहं न कथयामि ईश्वरः कुत्र वर्तते इति किं वक्तव्यं भगवद्गीता कथयति हृद्देशेऽर्जुन तिष्ठति हृदये वर्तते स्वर्गे न वर्तते अस्माकं हृदये वर्तते अस्माकं हृदये न वयमेव शिवानन्दरूपः चिदानन्दरूपः शिवोऽहम् अहमेव शिवः अद्वैतभावना ईश्वर अभिसम्बन्धिः जीवः ईश्वरः कथं भवति इति द्वयोः सन्धि अभिसन्धिः एतानि ग्रन्थानि लिखितवान् 22 सर्गात्मकं नैषधीयचरितमहाकाव्यम् प्रथमश्लोकः निपीय यस्य क्षितिरक्षणकथाः तथा द्रियन्ते विबुधा सुधामपि एकस्मिन् पक्षे अमृतकुम्भः एकस्मिन् पक्षे नलदमयन्ती कथा स्थाप्यते चेत् देवाः अपि सुराकुम्भम् अमृतकुम्भं न स्वीकुर्वन्ति नलदमयन्ती कथां स्वीकुर्वन्ति तादृश नलदमयञ्चोः कथाम् अहं महाकाव्यरूपेण लिखामि निपीय यस्य क्षितिरक्षणः कथाः तदा द्रियन्ते विबुधाः सुधामपि इति आरभति नैषधीयचरितमहाकाव्यम् निषधदेशः तस्य राज्यस्य नाम निषधदेशः यदा अस्माकं राज्यस्य नाम किं भारतमिति वक्तव्यं तेलङ्गाणा इति न वक्तव्यं वयं भाग्यनगरं तेलङ्गाणा इति न वक्तव्यं एतत् सङ्कुचितं वयं सर्वे भारतीयाः प्रथमं भारतीयाः तदनन्तरं तेलङ्गाणा तदनन्तरं भाग्यनगरं वा अभाग्यनगरं वा अमरावती वा मरावती तदनन्तरं भवतु किन्तु प्रथमं तु भारतीया राज्यमिति चेत् स्टेट् वस्तुतः राष्ट्रं नाम राज्यं न भवति हिंदी भाषायां राष्ट्रं नाम नेशन राष्ट्रपतिः नाम केवलम् राज्यस्य पतिः वा गवर्नर् वा न राष्ट्रस्य समग्रस्य देशस्य
राष्ट्रपदं संस्कृतभाषायाम् अथवा औत्तरीयभाषासु देशवाचकं भवति। राष्ट्रं धारयतां ध्रुवम् इति विवाहेपि मन्त्रः वर्तते। कथं विवाहः, किमर्थं विवाहः क्रियते इति चेत् देशस्य रक्षणाय। अहं देशं रक्षणं करोमि, तदनन्तरमपि मम पुत्राः अपि देशरक्षकाः भवन्तु। तादृशपुत्राणाम् उत्पत्त्यर्थं विवाहं करोमि। राष्ट्रं तत्र मस्तके जीलकर्रा गुडं स्थाप्य एतदेव मन्त्रं तत् पठ्यते। राष्ट्रं धारयतां ध्रुवम् इति तत्र गच्छति। 22 सर्गात्मकं नैषधीयचरितं महाभारतप्रसिद्धा कथा वर्तते। प्रथमसर्गे अति दीर्घसमासाः, कठिनतमा भाषा, नाम विदुषां कृते प्रथमं वैदुष्यं सम्पादनीयं, ततः नैषधं पठनीयम्। उदिते नैषधे काव्ये क्व माघः क्व च भारवीः। नैषधकाव्यमागमतं नाम माघः नास्ति, भारवीः नास्ति, केवलं नैषधमेव। तादृशं महाकाव्यं तेन। उदिते नैषधे काव्ये क्व माघः क्व च भारवी। माघ भारवी नाम का कथा नैषधीयचरित श्रीहर्षस्य सकाशे। शैली अपि कठिनतमा, कठिना न, कठिनतरापि न, कठिनतमा। एकः द्वितीयश्लोकः वर्तते। अधीतिबोधाचरणप्रचारणैः दशाचतस्रप्रणयन्नुपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयं न वेद्मि विद्यासु चतुर्दश स्वयं। प्लेइंग विद द वर्ड्स। चतुर्दश चतुर्दश नाम एकः अर्थः चत्वारि उत्तर दश 14। चतुर्दश नाम चत्वारः दशाः। ज्ञानस्य चत्वारः दशाः भवन्ति। अधीति अध्ययनं, बोध टीचिंग, आचरणं प्राक्टिसिंग, तदनन्तरं प्रचारम् इति ज्ञानस्य चत्वारः दशाः भवन्ति। चतुर्दशाः अधीति बोधाचरणप्रचारणैः दशाचतस्रः प्रणयन्नुपाधिभिः। अयं नलः अधीतिं कृतवान्, बोधनं कृतवान्, आचरणं कृतवान्, प्रचारमपि कृतवान्। अत एव चतुर्दश इति कथ्यन्ते। कति विद्याः इति चेत् चतुर्दश इति कथ्यते। चतुर्दशानामपि चतुर्दशमनेन कृतम् इति कथयति। के ते चतुर्दश विद्याः? चतुर्दश विद्याः के? तत्र श्लोकः अंगानि अंगानि। ఎన్ని అంగాలు? కతి అంగాని? షట్ అంగాని। వేదాः చత్వారः। అవి ఆరు, ఇవి వేదాశ్చత్వారः। కతి సంజాతం? దశ। చతుర్దశ కావాలి కదా ఇప్పుడు మనకు। అంగాని వేదాः చత్వారः। తదనంతరం మీమాంసా, न्याय विस्तारः तर्कशास्त्र, पुराणं, तदनन्तरं त्रयोदशं पुराणम्, अष्टादश पुराणानि, अष्टादश उपपुराणानि।
ధర్మశాస్త్రంచ ధర్మశాస్త్రాన్ని గౌతమ ధర్మశాస్త్రం, ఆశ్వలాయన ధర్మశాస్త్రం, ఆపస్తంభ ధర్మశాస్త్రం, భరద్వాజ ధర్మశాస్త్రం, కలో పారాశర స్మృతి ఇది పారాశర ధర్మశాస్త్రం, ధర్మశాస్త్ర గ్రంథాన్ని. విద్యాఖ్యేతాః చతుర్దశ ఇది చతుర్దశ విద్యాః. షడంగాని కదా, వేదాంగాలు షట్. కానితాని ప్రథమం శిక్ష, వ్యాకరణం, నిరుక్తం, కల్పః, జ్యోతిషం, ఛంద అయిపోయింది. తర్వాత వేదాశ్చత్వారః, ఋగ్వేదः, యజుర్వేదः, సామవేదः, అథర్వణవేదः. మీమాంసా, న్యాయశాస్త్రం, తర్కశాస్త్రం. తదనంతరం పురాణాని, ధర్మశాస్త్రాణి ఇది చతుర్దశ విద్యా. కింటు అయం నలః చతుర్దశ విద్యానాం చతుర్దశత్వం అధీతి బోధాచరణ ప్రచారణ చతుర్భిః దశాభిః కృతవాన్ ఇది తత్ర లిఖితం వర్తతే. ప్రథమ సర్గే నలః దమయంతి చ తేషాం గుణాన్ శ్రుత్వా, నలః దమయంతి గుణాన్ శ్రుత్వా, దమయంతి చ నలగుణాన్ శ్రుత్వా ఆకృష్టౌ భవతః. నలః వనే విహరన్ ఏకం హంసం బలాత్ నయత్, ఒక హంసను పట్టుకుంటాడు. తదనంతరం హంసః కథయతి, హే నలా మమ దశ కిం వర్ణనీయం. ఏకైన శ్లోకేన స్వదశాం వర్ణయతి. మదేకపుత్రా జననీ జరాతురా, నవప్రసూతి వరఠా తపస్విని, గతిస్తయోరేష జనస్తమర్థయన్ అహో విధే త్వాం కరుణారుణద్ధినో. హంసః కథయతి నలం ప్రతి, మమ మాతుః అహం ఏకः ఏవ పుత్రः, మదేకపుత్రీ జననీ జరాతురా, జరా వృద్ధా, మమ మాతా వృద్ధా వర్తతే. గృహే స్నుషా కోడలు, నవప్రసూతి వరఠా తపస్విని. నవప్రసూతి బాలంత, బాలంత్రీన్ మరాఠీ భాషాయా. నవ నూతనతయా ప్రసూతిం దత్తవతి. నవప్రసూతి వరఠా తపస్విని. మమ గృహే వయం త్రయः ఏవ. ప్రథమం మమ మాతా వయోవృద్ధ, తదనంతరం మమ పత్ని బాలంత్రీన్, అహం. ఇదాनीं त्वया किं कृतं, माम् आकर्षितवन्तः, अतः मम गृहे अन्ये केवलं मम माता मम भार्या, किमपि कर्तुम् असमर्थौ. आहारमपि स्वीकरणं कर्तुं कष्टं भवति इति हंसः रुदन् नलं प्रति कथयति. तत् करुणावृत्तान्तं श्रुत्वा नलः शीघ्रमेव हंसं त्यजति. हे हंस गम्यतां, यदि भवान् नास्ति चेत् भवतः मातुः आहारः नास्ति, भवतः पत्न्याः अपि आहारः न लभ्यते, अतः गृहं गम्यताम् इति दयया बन्धीकृतं हंसमपि त्यजति. तदा हंस कथयति, हे नल, दयार्द्रहृदयः भवान्. तदा हस्ते आगतं मामपि यदा मया विलापनं कृतं मां त्यक्तवान्. तव सदृशी एतादृशी एव दमयन्ती वर्तते इति दमयन्त्याः कथां बोधयति. तत्रापि दमयन्ती वर्णनं बहु अधिकतया करोति. कथं दमयन्ती
निर्माणं कृतमिति चेत् ब्रह्मणा दमयन्त्याः मुखं निर्मातव्यमिति चन्द्रः वर्तते किल उपरि तस्य शरीरं सर्वं शुभ्रं वर्तते सुन्दरता न वर्तते तस्मात् किञ्चित् शरीरं नीत्वा दमयन्ती सर्जनं कृतवान् अत एव इदानीमपि चन्द्रे बिलं दृश्यते इति कथयति कृतसारमिवेन्दुमण्डलं दमयन्ती वदनाय वेधसा कृतमज्ज बिलं विलोक्यते दृढगम्भीरखनीखनीलमा चन्द्रे तत् नीलिमा वर्तते किल अङ्कः कथमागतमिति चेत् यदा एतां दमयन्तीं निर्मातुं चन्द्रात् किञ्चित् तत् तस्य तनुतः किञ्चित् नीतवान् अत एव तद् बिलं दृश्यते इति वर्णनं करोति हंसः अकथयत् हे नला तव सदृशी सा वर्तते का सा दमयन्ती अतः हंस कथयति अहं दमयन्ती सकाशं गत्वा तव सन्देशं श्रावयामि इति तत्र गत्वा दमयन्त्यै नलस्य औदार्यं बोधयति इति द्वितीयसर्गे प्रथमसर्गे केवलं नलवर्णनं द्वितीयसर्गे हंसः दमयन्ती सकाशं गत्वा नलेन सह विवाहं कुरु इति दौत्यं करोति तृतीयसर्गे अपि हंसः नलस्य गुणगानं करोति चतुर्थसर्गे नलदमयन्त्योः वियोगवर्णनं किमर्थमिच्छेत् नलः दमयन्तीं प्राप्तुमिच्छति दमयन्ती अपि नलेन सह विवाहं कर्तुमिच्छति तदनन्तरं चतुर्थसर्गे दमयन्ती वियोगवर्णनं नलः प्राप्यते वा न वा इति तस्याः वियोगवर्णनं तदा तस्य पिता भीमराजः भैमी इति कथ्यते भीमः दमयन्ती स्वयंवरं प्रकटयति स्वयंवरं पंचमसर्गे दमयन्ती विश्वप्रसिद्धा सुंदरी वर्तते अतः चत्वारः दिक्पालाः अपि चतुर्णां दिशां पालकाः सन्ति दिक्पालकाः इन्द्र अग्नि यम वरुण ते किं कृतवन्तः नाम अस्माभिरेव दमयन्त्या स्वयंवरं गत्वा दमयन्त्या सह विवाहः करणीयः इति चत्वारः दिक्पालकाः इन्द्रः अग्निः यमः वरुणः ते प्रथममेव ते श्रुतवन्तः दमयन्ती नलम् अभिलषति ते चिन्तितवन्तः यदि अस्माभिः दिक्पालकरूपेण गम्यते चेत् सा नाङ्गीकरोति इति चत्वारः दिक्पालकाः नलरूपं गत्वा नलरूपं धृत्वा स्वयंवरार्थं गतवन्तः तत्र नलः अपि आगमिष्यति नाम आहत्य पञ्चनलाः सञ्जाताः वास्तविकः नलः चत्वारः दिक्पालकाः नलरूपेण आगताः इन्द्रः वरुणः अग्निः यमः तत्र स्वयंवरे एकेनैव आकारेण पञ्चनलाः सन्ति तदा दमयन्ती हस्ते पुष्पहारं नीत्वा आगता तत्र राज्ञसमूहे पञ्चनलाः सन्ति अरे पञ्चनलाः कः वास्तविकनलः कः असत्यनलः कथं ज्ञातुं शक्यते तथा सरस्वती सखीरूपेण तत्र आगत्य एकैकस्य परिचयं
सरस्वती ब्रह्मणः पत्नी सा परिचयं ददाति। सप्तसर्गे दमयन्ती वर्णनं नखशिखवर्णनं सर्ग सर्वमपि केवलं दमयन्त्याः वर्णनम्। अष्टमसर्गे नलः दिक्पालकानां दूतो भूत्वा दमयन्ती सकाशं ते दिक्पालकाः कथयन्ति नल भवतः वाक्यं स शृणोति अतः भवान् त्वं गच्छतु तत्र गत्वा अस्माकं चतुर्षु एकं विवाहं कुरु इति भवता वक्तव्यमिति दिक्पालकाः एतं सन्देशहारकरूपेण प्रेषयन्ति। तदा नलः गत्या हे दमयन्ती चत्वारः दिक्पालकाः भवतीं वाञ्छन्ति अतः एतेषु चतुर्षु एकेन सह विवाहं क्रियतामिति कथयति। तदा सा कथयति दिक्पालः नाम दिक्पालो भवतु दिक्पालतातो वा भवतु अहं तु केवलं त्वामेव त्वया सह विवाहं करोमि नान्येन सह इति स्व अभिप्रायं प्रकटीकरोति। निश्चयेन कथयति नान्यं अहं विवाहं न करोमि केवलं त्वामेव विवाहं करोमि इति। तदनन्तरं दशम सर्गे दमयन्ती स्वयंवरः 11-12 सर्गेषु स्वयंवरार्थं ये आगताः राजकुमाराः सरस्वती एकैकं परिचयं ददाति। एकैकस्य अयं राजपुत्रः अंगदेशीयः अयं वङ्गदेशीयः अयं एतादृशः इति तस्य गुणगणान् सः एकैकस्य परिचयं सरस्वती आगत्य परिचयं करोति। 13 सर्गे तत्र पञ्चनलाः सन्ति। तदा सरस्वत्या किं करणीयम्? अयं प्रथमः नलः वर्तते अयं तु स्वशक्त्याम् इन्द्रसदृशः वर्तते इति हिण्ट् ददाति अयम् इन्द्रः इति। तदनन्तरं द्वितीयं दर्शयित्वा अयं द्वितीयनलः अग्निरिव तेजस्वी इति अग्निरिति कथयति। तृतीयं प्रदर्शयन् शत्रुसंहारं करोति यमः इव इति नाम अयं नलः न भवति यमः इति कथयति। एवं चतुर्थं प्रदर्शयन् इन्द्रः सञ्जातः। चतुर्थः कः? वरुणः। अयं सर्वेषामपि आनन्दकारकः। यदा वर्षं व्यवसाययोग्यं भवति अयमेव तादृशः महान् इति संकेतरूपेण सरस्वती चतुर्णां दिक्पालकानां परिचयं करोति। तदनन्तरं 14 सर्गे तस्याः पातिव्रत्यं दृष्ट्वा देवताः कथयन्ति तेन सह वास्तविकनलेन सह ओरिजिनल नल तेन सह तव विवाहो भवतु इति आशीर्वादं कुर्वन्ति। तदनन्तरं 15 सर्गे विवाहः नलदमञ्चोः विवाहः। कथं विवाहः क्रियते तत्र वर्णनं वर्तते। अद्यैव प्रारब्धं दि वर्ल्ड फेमस मैरेज रिलियंस अनंत राधिका इति वर्तते। ते जामनगर आगत्य एरोड्रामुतः सर्वं जामनगर तत्र पक्वान्नानपि कति सन्ति सहस्राधिकानि पक्वान्नानि। पुनरावृत्तिः न भवति एकैकस्य नवीनं नवीनं नवीनं। माइक्रोसॉफ्ट अधीनेतः सर्वे फिल्म स्टार्स all politicians all VIPs 3 days दिनत्रयं यावत्
तादृशरीत्या नलदमयञ्चोः विवाहः अतिसम्पन्नतया 15 सर्गे विपुलवर्णनं वर्तते, विवाहविपुलवर्णनं। तदनन्तरं 16 सर्गे विवाहभोजनं। सामान्यभोजनं नास्ति, विवाहभोजनं नाम विशेषभोजनं भवति। अधिकानि परिपक्वान्नानि अनेकविधानि शाकानि पाकानि तत्र 16 सर्गे तत्र प्रीतिभोजनमिति, विवाहप्रीतिभोजनमिति। तदनन्तरं 17 सर्गे तत्र कलिपुरुषः आगमिष्यति। आगच्छ चार्वाकसिद्धान्तान् सः बोधयति। चारुवाकः, चारु नाम सुन्दरतया, सुन्दरतया कथनं, तत् चार्वाकः भवति। स्वर्गः नास्ति, नरकः नास्ति, केवलम् एतदेव जन्म। अत्र आनन्दम् अनुभूयते चेत् स्वर्गः, अत्र आनन्दः नानुभूयते चेत् नरकः। पुण्यं नास्ति, पापः नास्ति, पुनर्जन्म नास्ति, पूर्वजन्म नास्ति, देवः नास्ति, राक्षसः नास्ति। सुन्दरतया कथनं। ऋणं कृत्वा घृतं पिबेत्, पुनरागमनं कुतः? भस्मीभूतस्य देहस्य पुनरागमनं कुतः? यावज्जीवं सुखं जीवेत्, दट्स् आल्। यदि धनं नास्ति चेत् ऋणं कृत्वा घृतं पिबेत्, भस्मीभूतस्य देहस्य पुनरागमनं कुतः? देहोत्पत्तिरेव जन्म, देहनाश एव नाशः, तदनन्तरं किमपि नास्ति, ततः पूर्वमपि किमपि नास्ति। पूर्वजन्म नास्ति, अपरजन्म नास्ति, स्वर्गः नास्ति, नरकः नास्ति, देवः नास्ति, राक्षसः नास्ति, किमपि नास्ति इति सुन्दरतया कथनं चार्वाकाः। सः कलिः आगत्य चार्वाकसिद्धान्तान् सः प्रचारं करोति। तदा 4 दिक्पालकाः, नाम दमयन्ती तैः साकं विवाहं न कृतवती, अतः कोपयुक्ता, अस्माकं न लब्धा किल, अतः कलिं प्रार्थयन्ति, हे कले प्रतिशोधनं क्रियताम् इदानीं। त्वं गत्वा तस्मै 8 कष्टान् दातव्यम् इति कलिं प्रेरेपयन्ति। येन केन प्रकारेण सः राज्यात् परिभ्रष्टः भवेत्, अरण्यवासः करणीयः, तत्रापि 8 कष्टानि यदा भवेत् तदा क्रियतामिति 4 दिक्पालकाः कलिं प्रार्थयन्ति। 18 सर्गे नलदमयन्ती विवाहानंतर रात्रिवर्णनम्। 19 सर्गतः 22 सर्गपर्यन्तं नलदमयन्त्योः दिनचर्या, देवतास्तुतिः, सूर्योदय चंद्रोदय, नलदमयन्त्योः विलासवर्णनम्। तदनन्तरं कलिः प्रतिशोधनं करोति इति वर्णनेन एतत् महाकाव्यं समाप्तिं गच्छति। पाण्डित्यपरिपूर्णं महाकाव्यम् एतत्, रघुवंशमिव सरलं न, अतिकठिनं, दीर्घसमासाः, जटिला भाषा, श्लोकाः अपि अनुष्टुप् एकमपि नास्ति, दीर्घछन्दः, शार्दूलविक्रीडितं, मत्तेभम्, इन्द्रवज्, नाम अतिदीर्घ श्लोकाः।
ऋतुपर्णः అది కూడా అత్ర వర్తతే महाभारतेपि वर्तते सः अश्वसारथिषु अग्रणी सारथि दि नंबर 1 रथचोदकेषु नंबर 1 प्रप्रथम अश्वभाषां जानाति स्वयंवरं समयः आगतः केवलम् एकमेव दिनं वर्तते निषधराज्यात् तत्र गन्तव्यं स्वयंवरार्थं सेकेंड स्वयंवरं समयः नास्ति तत्र गमनं दीर्घं वर्तते किं करणीयं तदा सः श्रुतवान् ऋतुपर्णः वर्तते सः सूर्यवेगेन रथान् प्रचोदयति सूर्यवेगेन मनोवेगेन इति ऋतुपर्णसकाशं गत्वा अयं नलः प्रार्थयति हे ऋतुपर्ण भवतः नाम श्रुतं शीघ्रप्रचोदकः भवान् मयापि स्वयंवरे गन्तव्यं समयः अल्पं वर्तते यदि न गम्यते चेत् कष्टं भवति अतः मयि पुण्यं कृत्वा मां तत्र नियतं मम रथस्य सारथिः भूत्वा मम एतद् उपकारं कुरु इति तदा ऋतुपर्णः वास्तविकतया सः अपि दमयन्तीं वाञ्छति सः उक्तवान् अहमपि लोकपालकाः इव दमयन्त्या विवाहं कर्तुम् इच्छामि भवतः इच्छा तदनन्तरं रे प्रथमं मां तत्र प्रेषय एतस्य प्रेमं श्रुत्वा तथैव दमयन्त्याः अस्मिन् प्रेम वर्तते इति ज्ञात्वा ऋतुपर्णः करोति अहं तव साहाय्यं करोमि यदि समये त्वं न गच्छसि चेत् सा प्राणार्पणं करोति तादृशी प्रेमनिष्ठा सा वर्तते अतः त्वां नयामि इति राजानं नलं प्रति उक्त्वा रथे उपविश्य अश्वानां कर्णेषु अश्वभाषायां तदा रथः भूमिम् अस्पृश्य भूमिस्पर्शः एव नास्ति लैक् एरोप्लेन् वायुमार्गे वायुवेगेनैव भूमिं न स्पृशति तादृशवेगेन भीमराज्ञः नगरं మహాభారతంలో ఉంది మహాభారతంలో ఇదంతా ఉంది అనేక అడవిలో వదిలేడు కానీ దాంట్లో ఉంది ఇతనికి ఉన్నది అతనికి ఎక్స్పర్ట్ ఇది నైషధంలో అది రాయలేదు కానీ దాంట్లో ఉంది అతను కూడా నల సమాన ఋతుపర్ణోపి ఋతుపర్ణస్య రాజర్షే శ్రవణం కల్మషాపం కలినాశనం ఇది వర్తతే తత్ర ఇక తర్వాత నల పాకः इति प्रसिद्धः पाकविषये भावेव एकः भीमः अन्यः नलः नलभीमपाकः इति नाम भीमः पाकः कृतः तत् अज्ञातवासे विराटनगरराज्ये पाचको भूत्वा कदा वंटवाडु एकसंवत्सरं यावत् अनेकानि पक्वान्नानि कृत्वा तत्र प्रसिद्धिं गतः तदैव नलोपि पाकशास्त्रे प्रवीणः वर्तते तत्र चाटुपद्यः वर्तते स्वयंवरे बहवः आगताः तदा दमयन्ती पृच्छति स्म एकैकं प्रति भवान् कस्मिन् कलायां तव वर्तते प्रावीण्यं वर्तते कस्यां कलायां प्रवीणः एकः उक्तवान् अहम् अश्वचोदने प्रवीणः एकः उक्तवान् अहं खड्गयुद्धे प्रवीणः एकः उक्तवान् अहं बाणयुद्धे प्रवीणः
नलमपि पृष्टवती कस्यां कलायां पाककलायां तदा चेत् अङ्गीकरोमि मम कार्यं स्वप्रवृत्ति भवानेव करोति चेत् अहं सुखेन भोक्तुं शक्यते किमर्थमिति चेत् यदा पाकः क्रियते तदनन्तरं भोक्तुम् इच्छा न्यूनं भवति किमर्थमिति चेत् पाकसमये एव अक्षिभ्यां भोजनं कृतं मुखेन न रसनया न अक्षिभ्यां तत् दृष्ट्वा तदनन्तरम् आस्वादनसमये यदि अन्यस्मिन् गृहे भोजनाय गम्यते चेत् अधिकं भोजनं क्रियते गृहे भोजनं क्रियते चेत् स्त्रीभिः अल्पं किमर्थमिति चेत् अक्षिभ्यां दृष्टं दमयन्ती चिन्तितवती स्वप्रभृति अयमेव पाकं करोति आनन्दतया आस्वादयितुं शक्यते इति यदा पाकविद्यायां प्रवीणः उक्तवान् तदा आनन्देन तम् अङ्गीकृतवती इति चाटुपद्यं वर्तते। एतेन तु महाकाव्येन न लिखितं किन्तु महाभारते तदनन्तरं स्वल्प अपचारेण कलिः प्रविष्टः नलस्य शरीरे स्वल्पमेव अपचारः దట్ కెన్ బి ఇగ్నోర్డ్ కానీ కడుక్కోలేదు ఇతను తొందర మీద కాళ్ళు కడుక్కోకుండా వచ్చాడు లఘుశంకాం కృత్వా పాద ప్రక్షాళనం అకృత్వా ఇదానీంతన కాలే కేపి న కుర్వంతి తస్మిన్ కాలే కుర్వంతః ఆసన్ కింటు అయం ఏకస్మిన్ దివసే శీఘ్ర కాల కారణాత్ पाद प्रक्षालनं न कृत्वा आगतवान् तस्मिन्नेव समये कलिः तस्मिन् शरीरे प्रविष्टः तदनन्तरं कष्टाः आरब्धाः यदा गृहमागतं तावत्पर्यन्तमेव दायादयः आगत्य राज्यं स्वीकृतवन्तः यदि तत्र स्थीयते चेत् ते मारयन्ति अतः दमयन्तीं नीत्वा केवलं नलदमयन्ती द्वावेव अरण्यं गतवन्तः अरण्ये केवलं यत् वस्त्रं धृतं तेनैव ते गतवन्तः किमपि अन्यदपि नास्ति तस्य शोधनं करणीयम् अर्धं धृत्वा अर्धशोधनं भोजनं किमपि नास्ति तावत् तत्र पक्षिणः आगताः तान् पक्षीन् दृष्ट्वा पक्षीणि ग्रहणीयानि इति कृत्वा स्वस्य उत्तरीयं तेषाम् उपरि दत्तवान् तद् पर्याप्तं न भवति इति धोति इति नीत्वा तस्य उपरि दत्तं पक्षिणः वस्त्रमपि नीत्वा गतवन्तः इदानीं पक्षिः वस्त्रमपि गतं तादृश अष्टकष्टानि कलिना अपचारस्तु अल्पः किन्तु कष्टम् अधिकं कष्टम् అన్నీ ఇక కష్టాలే ఇక ఉన్నదంతా అరణ్యమే ఇల్లు లేదు ఏమీ లేదు ఇవన్నీ సహించి సహించి చిట్ట చివరికి మళ్ళీ సుఖాంతేన పునః మహాభారతే నలదమయంతి కథ తత్ర సమాప్యతే సంస్కృత సాహిత్యే నలదమయంతి కథారూపాణి ఏతదేవ న అన్యానపి బహూని మహాకావ్యాని సంతి నాటకాని సంతి నలదమయంతి కథ दमयन्ती अपि पतिव्रता शिरोमणि तादृशे एतादृशकष्टेष्वपि सा तेनैव साकम् अहं त्वयैव साकं वसं तदा सः कथयति किमर्थम् अत्र वसति गृहं गम्यतां भव मातृगृहं गम्यतां तथा अहल्या द्रौपदी तारा नास्ति सीता मंदोदरी तथा पंचकं नाह पठेन्नित्यं पंचकन्याः అని కాదు వీళ్ళెవరు కన్యలు కాదు కదా కన్య అంటే అవివాహిత వీళ్ళ ఐదుగురు కూడా సుమంగళిలు సుమంగళ్య హాయతే కదా పంచకన్యా అని ఎట్లా అంటాము కాబట్టి పంచకం నాహ నరహ నాహ నాహ నరహ పఠన్ నిత్యం
महापातकनाशनम्। अहल्या ज्ञायते एव, गौतम महर्षेः पत्नी। गौतमः नाम न्यायशास्त्रस्य, तर्कशास्त्रस्य न्यायदर्शनसूत्रप्रणेता गौतमः। तस्य पत्नी अहल्या। तयोः पुत्रः शतानन्दः। सीतारामयोः विवाहं शतानन्दः जनकस्य पुरोहितः, दशरथस्य पुरोहितः वसिष्ठः, जनकस्य पुरोहितः शतानन्दः। शतानन्दः अहल्या गौतमयोः पुत्रः नाम तादृशपुत्रः वर्तते। तदनन्तरम् इन्द्रस्य आगमनं कृतम्। एषः तपः कर्तुम् उत्तरदिक् प्राप्तवान्, सापि पाषाणं सञ्जाता। अतः तयोः पुत्रः शतानन्दः जनकस्य समीपं मिथिलानगरम् आगत्य जनकराज्ञः पुरोहितः। सा अहल्या। द्रौपदीं तु वयं जानीमः। द्रौपदी नाम यज्ञगुण्डात् समुत्पन्ना, अग्नेः आगता, सीता इव। सीता यदा भूमेः उत्पन्ना तदा द्रौपदी अग्नेः अग्निगुण्डात्, యాజ్ఞసేని ఆమెనే యజ్ఞము నుంచి అది తత్ర సింగిల్ పాయింట్ ఏజెండా ద్రుపదः యజ్ఞం కృతవాన్। తస్మిన్ యజ్ఞే ఏకः ఏవ ఉద్దేశः సంకల్పः, మాం అర్జునः బంధీకృత్య ద్రోణాచార్యस्य పాదే అపాతయత్। द्रोणः अर्जुनस्य अस्त्रविद्यां सर्वं बोधयित्वा तदनन्तरम् अर्जुनः कथयति गुरुदक्षिणा किं दातव्यं, गुरुदक्षिणा एकमेव, मम सहाध्यायी सतीर्थः। किन्तु यदा राजा सञ्जातः तदा अहं गतवान् तत्र। किमर्थमिति चेत् मम पुत्रः रोदनं करोति अश्वत्थामा। अतः क्षीरार्थम् एकां गां दीयतां रे मित्रा इति अहं तत्र गतं। किन्तु सः कारे राजुलु राज्यमुल गलगवे गर्वोन्नतिंजंदरे वारेमी सिरि मूटगट्टुकोनि पोवंजालिरे पृथ्वीपै। अहं द्रुपदः एकस्मिन्नेव गुरुकुले एकस्मिन्नेव पात्रे भोजनं कुर्वन् एकस्मिन्नेव मंचे शयनं कुर्वन् पठितवन्तः। तादृशाः अहं गत्वा मम शिशुः रोदति अश्वत्थामा, क्षीरार्थम् एकां गां दीयताम् इति प्रार्थये चेत् त्वं कः, त्वं न जानामि इति अहङ्कारयुक्तवाण्या मम अपमानं कृतवान्। अर्जुन तं सप्राणं मम पादपतनं कुरु, पातय, तदेव गुरुदक्षिणा भवति इत्युक्तवान्। अवश्यमिति अर्जुनः अस्त्रं जानाति। एकेनैव अस्त्रेण द्रुपदमानीय द्रोणाचार्य पादयोः अपातयत्। अवमानेन पीडितः द्रुपदः गृहं गत्वा प्रतिशोधनं कर्तव्यं। द्रोणः एवं करोति वा? सर्वेषां समक्षतः माम् एवम् अपमानं करोति वा? तं मारयामि। तदर्थं यज्ञं करोमि। यज्ञे संकल्पः किमिति चेत् द्रोणाचार्य मारकं पुत्रं देहि, तदेव मह्यं पुत्रं देहि, सः द्रोणाचार्यं मारयेत्, तादृशपुत्रं देहि। तेन तत्कृतम्। अर्जुनोऽपि विचारणीयं वा, गुरुणा उक्तं चेत् तत् युक्तं वा अयुक्तं वा इति विचारम् अकृत्वा, अरे वयसा अयं ज्येष्ठः, अहं ज्येष्ठः,
तस्य वयः कः बालकः सां मां बाणेन बन्धीभूत्वा द्रोणाचार्यपादे पातयति वा? अतः अर्जुनं स्वकरे स्थापयित्वा यदा नाट्यं कारयति तादृशीं पुत्रिकां मे देहि। तदनन्तरम् अर्जुनं मां जामातरं करोमि, मम पुत्र्या सह विवाहं करोमि, पुत्री कृते कथयामि स्वप्रभृति तव कार्यक्रमः एकः एव, भर्तारं मुष्ठ्यौ स्थापयित्वा नाट्यं कारय इति यज्ञम् अकुर्वत्। द्रोणाचार्यमारकं पुत्रम् अर्जुनं स्वमुष्ट्यां स्थापयित्वा सा किं करोति? तदेव करणीयम्, अन्यत् न करणीयं। भोजनं कुरु, भोजनं कर्तव्यं, शयनं कुरु, शयनं कर्तव्यम्, अद्य उपवास। तादृशीं पुत्रिकां देहि, तादृशं पुत्रं देहि, तादृशीं पुत्रिकां देहि इति यज्ञं कृतवान्। यज्ञातु युग्म कवलपिल्ललु द्रौपदी दृष्टजुम्न। अतएव दृष्टजुम्नः एव महाभारतयुद्धे खड्गं नीत्वा यदा धर्मराजः कथयति अश्वत्थामा हतः कुञ्जरः इति अन्तः अश्वत्थामा हतः इति उच्चैस्वरेण नरो वा कुञ्जरो स्वयमपि न शृणोति, तादृशरीत्या कथयति। यदा मम पुत्रः एव गतः किमर्थं मम जीवितं? कदा सर्वे पितरः पुत्रस्य पुत्रिकायाः अभिवृद्धिं वाञ्छन्ति। तादृशपुत्रः एव नास्ति चेत् किमर्थं मया जीवितव्यमिति मम पुत्रं यः मारितवान् तस्य प्रतिशोधनं करोमि इति अक्षिणी निमील्य ज्ञानेन मार्गेण तं शत्रुं ज्ञातुं प्रयत्नं कृतवान्। तदा दृष्टजुम्नः आगत्य खड्गं नीत्वा द्रोणस्य वधं करोति। तथैव द्रौपदी अपि अर्जुनं विवाहं कृत्वा अर्जुनः द्रौपद्या यदुच्यते तदेव करणीयं, तादृशम्। अहल्या द्रौपदी, तदनन्तरं तारा। तारा శబ్దేన ఇద్దరున్నారు, ఒక తార కాదు. ఒక తారనేమో పైన, ఇంకొక తారనేమో వాలి భార్య తార. అదేమో తారా శశాంకం, ఇక్కడనేమో తారా వాలి. ఆమె కావచ్చు, ఈమె కావచ్చు, ఇద్దరు కూడా శక్తిమంతుడు. తారా శశాంకం చంద్రుడు, ఆమెనేమో తార బృహస్పతి భార్య. వాస్తవికతయ బృహస్పతి పెళ్లి చేసుకున్నాడు. బృహస్పతే సకాశే చంద్ర శిష్య పాఠం పఠతి స్మ, किन्तु तारा तं शिष्यं सुन्दरः, चन्द्रः नाम सुन्दरः भवति, तस्मिन् अनुरक्ता भवति इति तारा शशाङ्कं तत्. अत्र तारा बालेः पत्नी महाराणी तारा, एषापि पतिव्रता महाशक्तिस्वरूपिणी, शक्तिस्वरूपिणी. श्रीराममपि प्रश्नान् पृच्छति, हे श्रीराम, यदि विरोधः भवति मम भर्त्रा साकं, समक्षे आगत्य डैरेक्ट् साक्षात् युद्धः करणीयः, पृष्ठे स्थित्वा बाणेन मम भर्तारं त्वम् अमारयत्. धर्ममूर्तिः भवान् इति कथ्यते,
धर्ममूर्तिः नाम धर्मः नाम युद्धं कर्तुं शक्यते, किन्तु सम्मुखे आगत्य युद्धः करणीयः किल, ब्याक् स्टेपिङ्ग्, पृष्ठतः युद्धकरणम्, एतद् धर्मो भवति वा राम इति श्रीराममेव पृच्छति, धर्मस्वरूपिणं श्रीराममेव पृच्छति। तादृशी धर्मशास्त्रनिपुणातारा यदा भर्ता युद्धार्थं गच्छति तदा कथयति, हे भर्तः मा गम्यताम्, इतः पूर्वमेव भवान् गत्वा सुग्रीवं पराजित्य आगतः, पुनः सः युद्धार्थम् आगच्छति इति चेत् तेन सह श्रीरामः वर्तते इति मया श्रुतम्। श्रीरामः नाम धर्मस्वरूपः, सृष्टिस्थितिलयकारकः, सः यद्वाञ्छति तदेव भवति। अतः तेन साकं युद्धं कृत्वा जयं न प्राप्नोषि इति भर्तारं वारं वारं कथयन् निवारयितुं प्रयत्नं करोति, किन्तु सः न शृणोति, गच्छति। तदनन्तरं श्रीरामः वालिनं मारयति। तदा श्रीरामं पृच्छति, हे श्रीराम, धर्ममूर्तिरिति कथ्यते, एष धर्मो वा? पृष्ठतः स्थित्वा बाणं त्यजसि, अधर्मेण मम भर्तारं मारितवान्, तेनैव बाणेन मह्यमपि मुक्तिं प्रसादय, मामपि मारय, भर्तृविहीनहं न वाञ्छामि अत्र स्थातुमिति कथयति सः। तदा श्रीरामः कथयति, हे मातः, त्वया उक्तं धर्म इव, धर्मं न, धर्म आभासः, उपरि धर्म इव वर्तते, साक्षात् आगन्तव्यं युद्धं करणीयमिति। किं त्वं न जानासि वा, तव भर्तुः ब्रह्मवरः वर्तते, यः सम्मुखे आगमिष्यति तस्य अर्धं बलम् आगमिष्यति, तस्य मरणं कदापि न भवति। किमर्थं चेत् स्वबलम् अन्यस्य अर्धबलम्, अत्र ये सन्ति तेषां कृते ओन्लि अर्धबलमेव, अस्य कृते तेषाम् अर्धबलं स्वस्य बलं सर्वदा अस्यैव अधिकं बलं भवति। यत् जन्म प्राप्तं तस्य मरणम् अवश्यं करणीयं, प्रकृतिनियमः वर्तते, तस्य मरणाय अन्यः मार्गः नास्ति। तदपि त्वं कथयसि, अहं पृष्ठतः कृत्वा युद्धं कृतवान् इति, अहं तदेव कथयामि। हे तारा, भवान् भर्ता अथवा भवती वा मर्कटः, अहं राजपुत्रः, अहम् अरण्ये वेटकु आगतवान्, तस्मिन् यदि यः कोऽपि मृगः दृष्टः, मृगं दृष्ट्वा तत्र गत्वा सम्मुखेन बाणं त्यक्तव्यमिति धर्मो वर्तते वा? मृगः दृष्टः यत्र दृष्टो वा तदेव मर्कटः, जन्तुरेव। वाली नाम जन्तुः, मया मृगया वेट, मृगयायां पृष्ठतः न करणीयं, सम्मुखे आगन्तव्यमिति नियमः वर्तते। उच्यतां, हे मातः, उच्यतां वर्तते वा? मृगयापि शास्त्रं वर्तते, तत्र वर्तते वा? ये अपि अनुपालयन्ति वा? ये मृगयां कुर्वन्ति ते मृगं दृष्ट्वा बाणं त्यजन्ति वा? न, सम्मुखे सम्मुखे आगच्छ वा? उच्यतां, हे मातः, त्वमेव उच्यताम् इति कथय। अन्यदपि कथयामि, हे मातः, श्रूयतां। किमर्थं तव भर्तारमहं मारितवान्? वास्तविकतया अहं न मारितवान्, अहं निमित्तमात्रं। तव भर्ता, तव मरदि सुग्रीवः, सुग्रीवस्य पत्नी रुमा वर्तते, अनुजस्य पत्नी नाम दुहितृतुल्या भवति, सोदरी तुल्या भवति। किन्तु अयं वाली
तया साकं रमते तत् कर्तुं शक्यते वा? धर्मसंस्थापकः अहम्, अधर्मः यत्र दृश्यते तस्य प्रतीकारः प्रतिशोधनं कर्तव्यं। न मया क्रियते तस्य पापः एव तस्य मरणस्य कारणम् अभूत्। तच्छ्रुत्वा तारा श्रीरामस्य पादयोः पतित्वा अज्ञानेन मया उक्तं श्रीराम धर्ममूर्तिः भवान् कुत्र? धर्महीनः मम पतिः। अरे अनुजस्य पत्नी दुहितृतुल्या सोदरीतुल्या सुग्रीवः तत्र गतः इति तस्य भार्यामपि अयमेव। तत् पापस्य प्रायश्चित्ताय पापफलमेव। पापफलं यदा तां सः स्वीकृतवान् तस्मिन्नेव दिने सः मृतः। वास्तविकतया अहं निमित्तमात्रं भवामि। धर्माधर्म संस्थापनार्थाय अधर्म पापिष्ठान् निवारयितुं मम अवतारः वर्तते। सा पादयोः पतित्वा अज्ञानेन मया उक्तं। रामचन्द्र कृपां देहि, तस्य पापः एव तम् अमारयत्। यस्य कस्यापि शत्रुः नास्ति मित्रं नास्ति तस्य पुण्यपापावेव कारणं भवति इति तारा वेदान्तं प्रबोधयति। तादृशी तारा वर्तते। सा तारा तु बृहस्पतेः भार्या नाम भर्तुः ज्ञाने अर्धं। किमर्थमित्येत् पठनस्य आवश्यकता नास्ति। गृहे यदा यदा पाठं प्रबोधयति तत्र शिष्याः शृण्वन्ति वा न वा न जाने, किन्तु पत्नी तु अवश्यं शृणोति। श्रवणेन तस्य ज्ञानम् आगतमेव। तादृशी ज्ञानसम्पन्ना तारा अहल्या, द्रौपदी, तारा, तदनन्तरं मन्दोदरी, मंद उदरं, तस्य उदरं कृशं वर्तते। मन्दोदरी रावणं प्रबोधयति, हरे रावण एवं मा क्रियतां रे। यदि तव पत्नीम् अन्यः अपहरति चेत् तव कष्टं भवति वा न वा? अन्यस्य पत्नीं किमर्थम्? अरे वयम् अत्र बह्व्यः सन्ति, अस्माभिः सह रम्यतां, तां त्यजताम् इति प्रतिक्षणं प्रबोधयति। प्रतिक्षणं तादृशी महानुभाव मन्दोदरी। रावणः यादृशः दुष्टः तादृशी शिष्टा मन्दोदरी। पतिव्रता, धर्ममार्गानुवर्तिनी। सः जानाति अवश्यं मम पतिः अधर्मस्य फलम् अनुभवति। यदा रावण मृतः, रामेण मारितः, तदा सः चिन्तयत् मम भर्ता तु बलि, वालिनमपि कक्षायां स्थापयति स्म। तादृशः सर्वे देवाः, दिक्पालकाः, नवग्रहाः सर्वेपि मम भर्तुः भयं प्राप्नुवन्ति। यत् तद् बोधयति तदेव कुर्वन्ति। तादृशः बलशाली अपि काषायाम्बरधारिणः केवलं एकेन अस्त्रेण मारितः इति तं द्रष्टव्यमिति यदा सा आगता, तदा रामः एकस्मिन् पाषाणे उपविश्य चिन्तनं करोति स्म। मम जानकी कृते रामरावणयुद्धः सञ्जातः, बहवः पशवः सञ्जाताः। तादृशं धर्मतत्परं श्रीरामं दृष्टवती सा तारा मंदोदरी। एते पंचकं नाह पठेन्नित्यं महापातकनाशनमिति। ओके, पुनः आगामी शुक्रवासरे पुनर्मिलामः। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु,
मा कश्चित् दुःखभाग् भवेत्।